अथ श्रीमद्भागवतमहापुराणं स्कन्दं 2 अध्यायं 6 श्लोकास् 16 to 30। स्वधिष्ण्यं प्रतपन् प्राणो बहिश्च प्रतपत्यसौ एवं विराजं प्रतपन् तपत्यन्तर्बहिः पुमान् तपति अन्तर्बहिः पुमान् सोमृतस्याभयस्येषो सोमृतस्याभयस्य ईशो मर्त्यमन्नं यदत्यगात् महिमैष ततो ब्रह्मन् पुरुषस्य दुरत्ययः पादेषु सर्वभूतानि पुंसस्थितिपदो विदुः अमृतं क्षेममभयं त्रिमूर्ध्नो धायि मूर्धसु पादास्त्रयो बहिश्चासन् अप्रजानां य आश्रमाः अन्तस्त्रिलोक्यास्त्वपरो गृहमेधो बृहद्व्रतः श्रुति विचक्रमे विश्वं शासनानशने उभे यदविद्या च विद्या च पुरुषस्तु भयाश्रयः यस्मादण्डं विराड्जज्ञे भूतेन्द्रियगुणात्मकः तद्द्रव्यम् अत्यगात्विश्वं गोभिः सूर्य इवातपन् यदास्य नाभ्यान्नलिनात् अहमासं महात्मनः नाविदं यज्ञसंभारान् पुरुषावयवादृते तेषु यज्ञस्य पशवः सवनस्पतयः कुशाः इदं च देवयजनं कालश्चोरुगुणान्वितः वस्तून्योषधयः स्नेहा रसलोहं मृदो जलम् रुचो यजूंषि सामानि चातुर्होत्रं च सत्तमा नामधेयानि मन्त्राश्च दक्षिणाश्च व्रतानि च देवतानुक्रमः कल्पः सङ्कल्पस्तन्त्रमेव च गतयो मतयः श्रद्धा प्रायश्चित्तं समर्पणम् पुरुषावयवैरेते सम्भाराः सम्भृता मया इति सम्भृतसम्भारः पुरुषावयवैरहम् तमेव पुरुषं यज्ञं तेनैवायजमीश्वरम् ततस्ते भ्रातर इमे प्रजानां पतयो नव अयजन् व्यक्तमव्यक्तं पुरुषं सुसमाहिताः ततश्च मनवः काले ईजिरे ऋषयो परे पितरो विबुधा दैत्या मनुष्याः क्रतुभिर्विभुम् नारायणे भगवति तदिदं विश्वमाहितं गृहीतमायोरुगुणः सर्गादावगुणस्वतः सर्गादौ अगुणस्वतः